student scholars in association with Goa Headmasters Association. नमो नमः। अस्मिन् वर्गे सर्वेषां स्वागतम्। सुजलां सुफलां प्राकृतिकसौन्दर्यस्य महासागरः एषः गोमन्तकप्रदेशः। अस्मिन् प्रदेशस्य उपरि पोर्तुगीजशासकैः आक्रमणम् अभवत् इति भवन्तः सर्वे जानन्ति एव। सार्धचतुश्शतवर्षपर्यन्तं पोर्तुगीजशासनद्वारा पीडितः एषः प्रदेशः शीघ्रातिशीघ्रं मुक्तः भवेत् इति दृढा इच्छा सर्वेषां मनसि आसीत् एव। गोवामुक्तेः ध्यासः मनसि धृत्वा सर्वे गोमन्तकीयाः तादृशानि प्रयत्नानि अकुर्वन्। केचन आन्दोलनं कृतवन्तः, केचन जनाः सत्याग्रहं कृतवन्तः, केचन जनाः स्वस्य बलिदानम् अपि अयच्छन्। तेषु गोवामुक्तिसङ्ग्रामे सहभागं स्वीकृतवान् आसीत् भाऊसाहेब बान्दोड्कर महोदयः। तर्हि अद्य दिने तस्मिन् विषये किञ्चित् अधिकं ज्ञातुं प्रयत्नं कुर्मः। अद्य वयं गोमन्तभूषणं श्रीमान् भाऊसाहेब बान्दोड्करः इति पाठं पठामः। अष्टमः पाठः गोमन्तभूषणं श्रीमान् भाऊसाहेब बान्दोड्करः। प्रत्येकस्मिन् पाठे केचन बिन्दवः सन्ति। अस्मिन् पाठे स्म अव्ययप्रयोगः तथा च आत्मनेपदप्रयोगः। अस्मिन् पाठे स्म अव्ययस्य प्रयोगः अस्ति। स्म अव्ययस्य उपयोगाय लङ्लकारस्य अभ्यासः आवश्यकः एव। अत्र वयं द्रष्टुं शक्यते स्म अव्ययस्य परिचयः अभ्यासः च लङ्लकारस्य ज्ञानम् अपि आवश्यकम्। आत्मनेपदप्रयोगस्य कृते आत्मनेपदधातूनां परिचयः अभ्यासः च आवश्यकः। यथा वर्तते, विद्यते, शोभते, सम्पद्यते। स्वतंत्र गोवा प्रान्तस्य प्रथमः मुख्यमंत्री श्रीमान् भाऊसाहेब बान्दोड्करः आसीत्। मार्च मासस्य 12 दिनाङ्के अस्य जन्मदिनं वर्तते। 19 डिसेम्बर् 61 वर्षे गोवा प्रान्तः मुक्तः जातः। तदा श्रीमान् भाऊसाहेबः गोवा प्रान्तस्य प्रथमः मुख्यमन्त्री अभवत्। मार्च मासस्य 12 दिनाङ्के अस्य जन्मदिनं वर्तते। अत्र केचन पर्यायवाची शब्दाः सन्ति, केचन विलोमपदानि सन्ति। पर्यायवाची पदं दिनं, पर्यायवाची शब्दः दिवसः। विलोमपदम् अस्ति प्रथमः, अस्य विलोमपदमस्ति अन्तिमः। सः छात्रेषु अतीव स्निह्यति स्म, अतः सः तेषु रमते स्म। छात्रान् अधिकृत्य सः विपुलानि कार्याणि अकरोत्। गोवामुक्तेः अनन्तरं छात्राणां कृते सः स्थाने स्थाने विद्यालयान्, क्रीडाङ्गणानि च निर्मितवान्।
छात्राणाम् उपरि तस्य विशेषस्नेहः अस्ति। अस्मात् कारणात् सः छात्रेषु रमते स्म। छात्रान् अधिकृत्य सः विविधानि कार्याणि अकरोत्। गोवामुक्तेः अनन्तरं छात्राणां कृते सः ग्रामे ग्रामे नाम प्रतिग्रामं तथा च स्थाने स्थाने प्रतिस्थानं विद्यादानार्थं विद्यालयान् तथा क्रीडार्थं क्रीडाङ्गणानि च निर्मितवान्। अत्र रमधातोः आत्मनेपदी रूपम् अस्ति रमते। स्म अव्ययस्य प्रयोगः अपि अत्र वयं द्रष्टुं शक्यते। केचन पर्यायवाची शब्दान् पश्यामः। छात्रः इति शब्दस्य कृते पर्यायवाची शब्दः अस्ति विद्यार्थी। विपुलानि बहूनि विद्यालयाः पाठशाला। अत्र एकः समासः अपि अस्ति। समासः नाम अव्ययीभावसमासः। स्थाने स्थाने प्रतिस्थानं, ग्रामे ग्रामे प्रतिग्रामम्। इतोपि एकः समासः अस्ति कर्मधारयसमासः। समासविग्रहः अस्ति विपुलानि च तानि कार्याणि च। विपुलानि कार्याणि। स्निह्यति इति शब्दस्य कृते विलोमशब्दः अस्ति कुप्यति। विपुलानि इति शब्दस्य कृते विलोमशब्दः अस्ति अल्पानि। भाऊसाहेबः छात्रेषु रमते स्म। अतः गोमन्तके अस्य जन्मदिनं छात्रदिनम् इति नाम्ना सम्पद्यते। भाऊसाहेबः छात्रेषु अतीव प्रियः। अतः विशेषतः गोवायां तस्य जन्मदिनं छात्रदिनम् इति नाम्ना सम्पन्नः भवति। बान्दोड्कर महाभागस्य पूर्णनामधेयं श्रीमान् दयानन्द बालकृष्ण बान्दोड्करः विद्यते। सः गोवाप्रान्तस्य जनैः सह वात्सल्येन सौहार्देन च व्यवहरति स्म। सः स्वभावेन अतीव सरलः दयालुः च अवर्तत। जनानां हितकार्यसम्पादनाय सः सततम् अग्रजवत् यतते स्म। अतः जनाः अपि वात्सल्येन तं भाऊ इति उक्त्वा तस्य अतीव आदरं कुर्वन्ति स्म। भाऊसाहेबस्य पूर्णनामधेयम् अस्ति श्रीमान् दयानन्द बालकृष्ण बान्दोड्कर महोदयः। गोमन्तकीयजनैः सह तस्य सम्बन्धः अतीव स्नेहपूर्णः। सः सर्वैः जनैः सह वात्सल्येन प्रेम्णा व्यवहरति स्म। स्वभावेन तु सः सरलः दयालुः अपि आसीत्। लोकहितार्थं सः सदा अग्रजवत् नाम ज्येष्ठबन्धोः सदृशं प्रयत्नम् अकरोत्। अस्मात् कारणात् एव जनाः अपि तं प्रेम्णा आदरपूर्वकं भाऊ इति उक्त्वा तस्य महत् आदरं कुर्वन्ति स्म। अधुना अपि गोवायां वयम् अपरिचितमनुष्यस्य कृते भाऊ इति नाम्ना एव आह्वयति। अत्र केचन सन्धियुक्तशब्दाः सन्ति। सर्वे अवधानेन शृण्वन्तु। सततम् अग्रजवत् इति उक्त्वा अतीव आदरः। केचन पर्यायवाची शब्दाः सर्वे शृण्वन्तु। सौहार्देन
प्रेम्णा स्नेहेन द्वितीयः शब्दः जनाः पर्यायवाची शब्दाः मनुजाः मानवाः सततं पर्यायवाची शब्दाः सदैव सर्वदा नित्यं निरन्तरम् आदरः पर्यायवाची शब्दः सन्मानः कानिचन विलोमपदानि शृण्वन्तु अग्रजः अनुजः आदरः अनादरः दयालुः क्रूरः सरलः वक्रः हितकार्यम् अहितकार्यं भाऊसाहेबः एकः निपुणः क्रीडापटुः अपि आसीत् सः क्रिकेट क्रीडां फुट्बाल् क्रीडां च क्रीडति स्म सः नैकानां क्रीडापटूनाम् अपि साहाय्यम् अकरोत् सः दानवीरः अपि आसीत् तस्य गृहम् आगतः कः अपि रिक्तपाणिः न गच्छति स्म भाऊसाहेबः एकः कुशलः क्रीडापटुः अपि आसीत् सः क्रिकेट् तथा फुट्बाल् क्रीडां च क्रीडति स्म नैकानां क्रीडापटूनाम् अपि सः साहाय्यम् अकरोत् दानवीरः तु तस्य अपरं नाम यः कोऽपि तस्य गृहं गच्छति स्म सः समाधानेन पुनः बहिः आगच्छति स्म नाम रिक्तहस्तेन न गच्छन्ति स्म रिक्तहस्तेन नाम मराठीमध्ये रिकाम्या हाताने अत्र कानिचन सन्धियुक्तशब्दाः सन्ति पश्यन्तु क्रीडापटुः अपि न एकानां क्रीडापटूनाम् अपि आसीत् गृहम् आगतः कः अपि अत्र केचन पर्यायवाची शब्दाः सन्ति अवधानेन शृण्वन्तु निपुणः कुशलः क्रीडा खेलः पाणि हस्तः करः गृहं भवनं सदनं गेहं विलोमशब्दाः दानवीरः कृपणः आगतः गतः समास अपि अस्ति समासः अपि अस्ति रिक्तपाणिः विग्रहः रिक्तं पाणौ यस्य सः बहुव्रीहि समासः तस्य विविधासु कलासु अपि रुचिः अवर्तत गोवा कला अकादमी तद् उदाहरणं गोवा कला अकादमी तत् उदाहरणं केचन सन्धियुक्तशब्दाः अत्र सन्ति तद् तदुदाहरणं रुचिः अवर्तत रुचिरवर्तत नैकानां कलानां मध्ये तस्य रुचिः आसीत् गोवा कला अकादमी तस्य महत्त्वपूर्णम् उदाहरणं तत्र अनेके उत्सवाः कार्यक्रमाः च प्रचलन्ति अनेककलानां ज्ञानदानस्य कार्यं तत्र भवति कला अकादम्याः परिसरः अतीव रम्यः रमणीयः च स्वमातरं स्वदेशं प्रति च तस्य मनसि दृढा भक्तिः प्रेमभावः च आस्ताम् गोवा मुक्तिसंग्रामे तस्य महत् योगदानम् आसीत् गोमन्तकविकासव्रतं धारयन् सः ज्ञानक्षेत्रे क्रीडाक्षेत्रे गोवा विकासक्षेत्रे च अहर्निशं प्रायतत
स्वस्य मातृभूमेः, स्वमातरं नाम स्वस्य मातृभूमि, स्वस्य मातृभूमेः प्रति तथा च स्वदेशं प्रति तस्य दृढा भक्तिः प्रेमभावः च आस्ता। गोवामुक्तिसङ्ग्रामे अपि सः विपुलं योगदानं दत्तवान्। गोमन्तकस्य विकासस्य व्रतं धृत्वा सः ज्ञानक्षेत्रे, क्रीडाक्षेत्रे तथा गोवा विकासक्षेत्रे च अहर्निशं प्रयत्नम् अकुर्वन्। अत्र केचन सन्धियुक्तशब्दाः सन्ति। च आस्तां, योगदानम्, आसीत्, अहः, निशम्। केचन पर्यायवाची शब्दाः सन्ति, कृपया शृण्वन्तु। अहः नाम दिवसः, निशा रात्रिः जननी। केचन विलोमपदानि सन्ति। प्रेमभावः, द्वेषभावः, स्वदेशः, परदेशः। अतः सतत उद्यमशीलः एषः महाभागः सर्वेषां प्रेरणास्थानं खलु। तस्य स्मरणार्थम् एव मीरामार सागरतटे एतस्य महाभागस्य स्मारकं शोभते। सदा प्रयत्नरतः एषः भाऊ सर्वेषां प्रेरणास्थानं खलु। तस्य स्मरणार्थं मीरामार तटे तस्य स्मारकं शोभते। अत्र केचन सन्धियुक्तशब्दाः सन्ति। सतत उद्यमशीलः, सततोद्यमशीलः। विलोमपदानि अपि सन्ति, शृण्वन्तु। स्मरणं, विस्मरणम्, उद्यमशीलः, अलसः। एतादृशः भाऊ अस्माकं सर्वेषां कृते प्रेरणास्थानं खलु। धन्यवादः।